लास्ट टाइम अश्विनी अश्विनी इति रूपाणि अश्विन् पदस्य तत्तु सम्यक् अस्ति, परन्तु तत्तु सम्यक् अस्ति, बट् ताट् तथा रूपाणि भवन्ति नपुंसकलिङ्गे, परन्तु इदानीम् अत्र पुल्लिङ्गस्य विवक्षा अस्ति इति कारणात् अश्विनौ अश्विनः इति रूपाणि भवेयुः। नकारान्त पुल्लिङ्गे अश्विन् शब्दस्य अश्विनौ अश्विनः इति रूपाणि भवन्ति, परन्तु समस्तपदे तु तथैव अश्विदेवौ अथवा अश्विकुमारौ इति एकः विषयः। अन्यः विषयः अग्रे भवति। महोदय, तर्हि पुल्लिङ्गपदे अश्विनौ खलु? दीर्घ अश्वि प्रथमाविभक्ति, अश्विनौ द्विवचनं। बहुवचने किम्? अश्विनः। ओके, धन्यवादः। अश्विनौ सूर्यपुत्रौ ते जानन्ति सर्वे। नकुलस्तु तथेत्युक्त्वा शीघ्रमारुह्य पादपम् अब्रवीत् भ्रातरं ज्येष्ठम् अभिवीक्ष्य समन्ततः पश्यामि बहुलान् राजन् वृक्षानुदकसंश्रयान् सारसानां च निह्रादम् अत्रोदकमसंशयम् ततो ब्रवीत् सत्यधृति कुन्तीपुत्रो युधिष्ठिरः गच्छ सौम्य ततः शीघ्रं तूर्णं पानीयमानय। नकुलस्तु तथेत्युक्त्वा भ्रातुर्ज्येष्ठस्य शासनात् प्राद्रवद्यत्र पानीयं शीघ्रं चैवान्वपद्यत। स दृष्ट्वा विमलं तोयं सारसः परिवारितं पातु कामस्ततो वाचमन्तरिक्षात् स शुश्रुवे। मातातसाहसं कार्षीर्मम पूर्वपरिग्रहः प्रश्नानुक्त्वा तु माद्रेय ततः व्यवहर्स्व च। मा कार्षीः इति अकार्षीः इति लुङ्लकारूपं भवति, तत् माङि लुङ् इति सूत्रमस्ति। तदनन्तरं पश्यन्तु, मा इति निषेधार्थवाचकः शब्दः, तत्र अकारलोपः लुङ् लकारस्य प्रयोगो भवति लुङ्लकरं। मा करोतु इति इत्येव अर्थः। मा करोतु इति लोट् लकारे भवेत्, परन्तु लुङ्लकारो भवति इति प्रयोगः दृश्यते, परन्तु तत्रापि अकारस्य लोपः। अनन्तरं 13 श्लोकः। अनादृत्य तु तद्वाक्यं नकुलः सुपिपासितः अपिबत् शीतलं तोयं पीत्वा च निपपातः। अनादृत्य तु तद्वाक्यं तस्य अशरीरिणः वाक्यम् अनादृत्य नकुलः सुपिपासितः, बहु पिपासा आसीत् तस्य। अपिबत् शीतलं तोयं पीत्वा च निपपातः। शीतलं तोयं जलं शीतलमासीत्, तत् पीत्वा सः तत् अपिबत् निपपात, अधः अपतत् भूमौ। ह इति तत्र आश्चर्यम् अथवा खेदजनक उद्गारः। ओहो इति, ओ Nakula disrespecting or without not listening to that sentence or whatever the sharirana from the sky, what he was hearing. He was very thirsty and he drank the water of the Sarovara, which was cold, and he
fell down. अग्रे कः पठितुमिच्छति? अहं पठामि महोदय। श्लोकद्वयम्। चिरायमाणेन कुले कुन्तीपुत्रो युधिष्ठिरः अब्रवीत् भ्रातरं वीरं सह देवम् अरिन्दमम् भ्राता चिरायते तात सह देव तवाग्रजः तं चैवानय सोदर्यं पानीयं च त्वमानय। चिरायमाणेन कुले कुन्तीपुत्रो युधिष्ठिरः अब्रवीत् भ्रातरं वीरं सह देवम् अरिन्दमम्। सो चिराय दीर्घ खलु चिरायमाणे दीर्घ समय। सो कुले कुन्तीपुत्रो युधिष्ठिरः कुले अब्रवीत् भ्रातरं वीरं सह देवम् अरिन्दमम्। चिरायमाणेन कुले इति सतिसप्तमी। ओ सती सप्तमी, ओके। सो नकुले चिरायमाणे, सो नकुलः दीर्घसमयपर्यन्तं न आगतः। तदा कुन्तीपुत्रः युधिष्ठिरः सहदेव भ्रातरं सहदेवम् अरिन्दमम् इति विशेषणः अस्ति सहदेव कृत खलु। सो शत्रूणां दमनं करोति इति खलु। सम्यक्। शत्रुञ्जयः। धन्यवादः महोदय। सो कुन्तीपुत्रः युधिष्ठिरः नकुलस्य दीर्घकालपर्यन्तं नकुलः न गतः। तदा सहदेवम् उक्तवान् भ्राता चिरायते तात सहदेव तव अग्रजः। सो हे सहदेव, तव अग्रजः न आगतः। क्षम्यताम्, चिरायते इत्युक्ते विलम्बं करोति। इदानीं विलम्बं करोति। तव अग्रजः भ्राता विलम्बं करोति, तर्हि च एव आनय सोदर्यं पानीयं च त्वम् आनय। तं च एव आनय सोदर्यं पानीयं च सोदर्यं पानीयं च सः उदर्यं त्वम् एव पानीयम् आनय सोदर्यं स उदर्यं। सो प्रथमं भवान् पिबतु, अनन्तरम् आगच्छतु। सम्यक् वा? सम्यक् अस्ति। ओके, सो प्रथमं भवान् पिबतु, अनन्तरम् अस्माकं सर्वाणां कृते पानीयम् आनय। सोदर्यमिति सहोदरम्। ओके, सहोदरतः सोदर सोदर। कथं सोदरः सः? बन्धु, भ्राता। सोदरः उदरः एकेन उदरेण जातः। समाने उदरे। सिब्लिंग्स आङ्ग्लभाषा। I didn't want to use English word. सिब्लिंग इत्युक्ते समान उदरं,
उदरे जातः आम् उदरात् जातः आद्रेयः Sahodara and Sodara, Saudaram. Is there any difference? Sahodara, Saudaram? No, the same. Saha udara, sa udara. The same. Arini. Arini means Shatru. Ari means Shatru. Ari or Arin? Ari. Ari. Harihi. Harihi. Like Harihi, samanam. Then what is this? No. Hari. One second. Pen is not working. Arindamam. अरिं दमयति इति अरिन्दमः अरिम् अरि इत्युक्ते शत्रुः यथा मुरारि अस्ति मुरारि मुरस्य अरिः मुरारि मुरस्य शत्रुः तथा एन् इस् अरिम् इति द्वितीया विभक्ति अरिं दमयति इति अरिन्दमः शत्रोः दमनं करोति इति अरिं दम अवगतम् अरिं दमयति इति अरिन्दमः ओके नेक्स्ट् तं च एव आनय सौदर्यं पानीयं च त्वम् आनय त्वं तम् आनय सहदेव आनय आनय द्विवारं कथम् अस्ति सौदर्यमपि आनय पानीयमपि आनयति ओके ओके सम्यक् सम्यक् अत्र सहदेव इति सम्बोधनं तव भ्राता चरायते अग्रजः इति नकुलः अग्रजः इति उक्तः सहदेवः अनुजः पुरा वर्गे मया चर्चितमासीत् यौ यमलौ भवतः तयोः प्रथमस्य जन्म यदा यस्य भवति सः अनुजः भवति इति परन्तु अत्र सहदेवः अनुजः अस्ति नकुलः एव अग्रजः इति उक्तमस्ति एकः विशेषः परन्तु लवकुशानां विषये तु कुशः अग्रजः इति श्रूयते तस्य अत्र कारणमपि भवति प्रायः अत्र नकुलसहदेवयोः विषये नकुलः अग्रजः सहदेवः अनुजः इति किमर्थं तत्र अश्विनौ देवौ सर्वदा समानकाले उद्भवतः समानकाले एव इत्युक्ते that you have to go into a little bit how in the Vaidyakiya Shastram how the twins are born. There are different types of twins. But anyway, so this Nakula Sahadeva, they are always together because of Tashi Deva. So because of that, this is my understanding. Because of that, Nakula Agraja, Sahadeva, Anuja. अग्रे अलङ्गोन्महोदय महोदय अस्तु महोदय
सहदेवस्तदेत्युक्त्वा तां दिशां प्रत्यपद्यत ददर्श च हदं भूमौ भ्रातरं नकुलं तदा सहदेवस्तदेत्युक्त्वा सहदेवः तथा यदि उक्त्वा दिशां प्रत्यपद्यत तां दिशां प्रत्यपद्यत तां दिशां प्रति आपद्यत सहदेवः तदा अस्तु तदस्तु युधिष्ठिरस्य वाक्यं श्रुत्वा सहदेवः वदति प्रतिवदति तदा I agree इति उक्त्वा दिशां तां दिशां कुत्र नकुलः गतवान् तस्य दिशां प्रति आपद्यत he started following the footsteps of the Nakula. That is, he went in the direction of where Nakula went before earlier. Dadarsha cha hadam bhumau bhrataram Nakulam tada tatra bhumau hatam, on the bhumau hadam bhrataram, the killed brother bhumau, he was lying on the ground. Tam drishtva Sahadeva Nakulam drishtva Nakulam cha dadarsha Nakulam dadarsha Nakulaka Nakulam Sahadeva Nakulam drishtavan tadarsha drishtavan iri. So Sahadeva on the advice of Yudhishthira, he went on the direction of, he said okay astu, he went in the direction of Nakula, and there he found on the ground his killed brother Nakulaha. That's idi artha slokasya artha. Sulabha asti. So Darshah is Tvanta Pratyay. Which one? Darshah Dadarsha is Krudanta, no? Tvanta Pratyay. Which one? Dadarsha? Dadarsha is not a Krudanta. Darshah. There is no Darsha. There is Dadarsha. Dadarsha, right? You are asking about this one, right? Darsha. Yeah. This is the Drisha Dhatu Litlakar. Litlakar. Pratama Purusha Ekavachanam. Dashtavan. Pashyat Nakulam Dashtavan. Okay, next who wants to read? Kumari Bhagini. Mahavaya. Namaskaraha. Namaskaraha. Namaskara. Vratrusokavisantaptastupastrushaya cha prapiditah avidudravapaniyam tato vagabhyabhashata मातात साहसं कार्षीर्मं पूर्वपरिग्रहः प्रश्नानुत्वा यथा कामं ततः पिब हरस्वः च अभिसन्तप्तः तृषया च प्रपीडितः सहदेवः
भातृशोक अभिसन्तप्तः तृषया अभिसन्तप्तः भ्रातृशोकाभिसन्तप्तः तृषया च प्रपीडितः तृषया प्रपीडितः अभिदुद्राव पानीयं ततः वागभ्यभाषत भातृशोक अभिसन्तप्तः तृषया पीडितः च अभिदुद्राव इत्युक्ते महोदय दुद्राव इत्युक्ते द्रवणमकरोत् धावनमकरोत् अभिदुद्राव ओके पानीयं दुद्राव अभिदुद्राव ततः वागभ्यभाषत नकुलः कथमासीत् नकुलस्य विशेषणं किमस्ति नकुलः न सहदेव विशेषणं किं सहदेवः इदानीम् आगतवान् अभिसन्तप्तः तृषया प्रपीडितः पानीयं ततः पानीयम् अभिदुद्राव वागभ्यभाषत वाक् अभ्यभाषत अभ्यभाषत इति उपसर्ग अस्ति अभि अभाषत खलु अभ्यभाषत You couldn't speak, right? He spoke. Who spoke? Vak spoke. Okay. Vak means that asharira purusha. Oh, okay. ततः आकाशे अभिभाषत वाक्यं Vak means the speech itself spoke. Speech means okay. There was nobody. The speech itself was heard. Spoke. मातात पुत्र मा साहसं कर्षि कर्षिः मम पूर्वपरिग्रहः पानीयं मम पूर्वपरिग्रहः अस्ति कार्षिः मम पूर्वपरिग्रहः अस्ति तत् कारणेन कुमार साहसं मा कुरु पानीयं पातुं पानीयं न पिब इति प्रश्नान् उक्त्वा यथा कामं ततः पिब हरस्वः च शान्तिभूतकाण्ड प्रश्न अनुक्त्वा प्रश्नान्
उक्त्वा प्रश्नान् उक्त्वा यथा कामं ततः सहदेवः पिब अपि च हरस्व हरस्व इत्युक्ते नयस्व इति इच्छा अस्ति जलं पातुम् इच्छा अस्ति यथा कामं ततः सः पिब हरस्व च समीचीनं लक्ष्मीकान्त महोदय एनी क्वश्चन् महोदय दुद्राव इत्युक्ते किम् सहदेव नकुल के शोक से संतप्त था. He was Nakula was पीडितः. I didn't get further अभिदुद्राव पानीयम तत्व भाषा. This is Trisha. Trisha means pipasa. Pipasa. Trisha, the pipasha. भ्रातृशोकाविसन्तप्तः. भ्रातृशोक इत्युक्ते किं सः पतितः आसीत् नकुलः तस्य. तं दृष्ट्वा शोकसंविघ्नः सः. पूर्वमेव शोकात् व्याकुलः सः सहदेवात् पुनः अपि च तृषया च प्रपीडितया पिपासितः आसीत्. अभिदुद्राव पानीयं प्रति जलं प्रति अभिदुद्राव. अभिदुद्राव इत्युक्ते अभ्यधावत्, धावितवान् इति. जलं प्रति धावितवान्, जलस्य समीपं शीघ्रं गतः. Means Sahadev was also wanting to drink. He was also having thirsty. Yeah. Then Bhatru Shoka bhi santapta. Sahadev ran for water. Is it like that? What is that? Bhatru Shoka visantapta means he was. Sahadev was Bhatru Shoka bhi santapta. Also अभिसंतप्त. शोक अभिसंतप्त. अभिसंतप्त. संतप्त means he was Pidita. He was a pidita, but also was a trushartha and trushartha prapidita. Like this. He was having pida because of trusha. Trusha. He was pidas. And Abhidudhaniyam, because of that he ran towards the jala, water. And then that Yaksha is invisible, he spoke. Abhyabhashata, adhi abhayata. अभाषत इति लङ्लकार रूपं भाष्यधातु. अभाषत अभि इति उपसर्ग. अभ्यभाषत मीन्स ही स्पोक टुवर्ड्स Sahadeva. He again says the same thing. Matata sahasam karshir mama pura parigraha prishnanupva yatha kaman tatha piva harasya. Yatha kaman means
यावदिच्छति तावत् पिब प्रश्नानुक्त परन्तु पूर्वं प्रश्नानुक्त प्रश्नान् प्रति उत्तराणि दत्त्वा अनन्तरं what is karshi मा काशीः इत्युक्ते मा करोतु Samyasam means this chaturyam means this sudden decision. Okay. That is what Yaksha says. You first answer my question and then we go. So this thing, this sarovar belongs to me. Don't what is sahasra last time you said? Don't do without thinking. Okay? Don't do that. Don't act without thinking. So first answer my questions. Tata piba harasvacha. Then you can drink and take the jalam yatha kamam as much as you like. Then the Sahadeva has not seen Nakula lying dead. He ran over to the water. He saw it, right? Not seeing Nakula. Dadarsha is there, right? Dadarsha means he saw. In the previous shloka, it is there. Vrataran nakulam bhumam patitam saha hatam saha sahadevah dadarsha. Sahadeva saw him. Now, he saw him, but he is very thirsty. In that thirsty, and then I'll find out what has happened to him later. So first let me drink the water. So he goes towards the water, but again he hears that Vani. So punah tadeva asti anadritya tatadvakyam sahadeva supipasitah apivachitalam toyam pitva cha nipapatah. Punah tasyapi samana gati bhavati. Yatha तद्वाक्यम अनादृत्य सहदेवः तस्य शरीरेणः वाक्यं वाचः वाक्यम् अनादृत्य अनादरं कृत्वा सहदेव अपि पिपासितः शीतलं तोयं पीत्वा सः अपि निपपात. Anybody want to read next one? Should I try to read? Yes, please. Atha bravit sa vijayam kuntiputro yudhishthira भ्रातरौ ते परिगतौ भीभत्सो शत्रुकर्षण तौ चैवानय भद्रं ते पानीयं च कमानय एवमुक्तगौडाकेशः प्रगृह्य शशरं धनुः अथ अब्रवीत सह विजयं कुन्तीपुत्र युधिष्ठिर. Sah Vijayam means he spoke. Vijayam. Vijayam. Who is Vijaya? Yudhishthiraha, Kuntiputra Yudhishthiraha. Vijaya Abravit. Vijaya is another name for Arjuna. Arjuna. Bhratarau te parigato. The brother has gone. Vivatso Shatrukarshana Parigato Bhrataro Parigato. Both the brothers have gone. Vivatso Pari means they are gone for long. Not just gone for long. Vivatso Shatrukarshana. This I didn't get. Vivatso Shatrukarshana.
Anybody else? Because of Shatru. No, Shatru, Karshana, Vivatsu, these are all Vijaya, Arjuna's other names. Acha, Vivatsu, Shatru. So Shatru, Karshana. Vivatsa. Shatru, Karshana is Sambodhanam. Vibhatso is also Sambodhanam. तस्य मूलशब्दः भवति विभत्सुः. विभत्सु यथा गुरु, हे गुरो, like that. विभत्सो, हे विभत्सो and Shatrukarshan. Shatrukarshan is similar to that Shatrunjaya, Arindama, like that. Shatrunam Karshanam itukte dukham dadati, karshayati iti शत्रुकर्षण. अनन्तरं बीभत्सुः. बीभत्सु इत्युक्ते पुनः शत्रूणां कृते भयम् उत्पादयति इति बीभत्सुः. सः अर्जुनस्य नाम, अन्यत् नाम बीभत्सु. सो बीभत्सु, हे अर्जुन, तव च एव आनय भद्रं ते पानीयं च तम आनय. दोनों both they went for bringing water, like that. Yeah. Bhadram te. Now what is te? I don't get. Pratrati means also. Anybody? Tava. Parigato. Tauja eva anaya bhadram te. Tava te paniyam cha tum. द्वितीया विभक्ति tam. So which one te? Aniyam Brataram. So Bratarau Dvitiya Vibhakti. Bratarau Dvitiya. What about te? Te Shashti Vibhakti. षष्ठी एकवचनं. तव इति पदस्य पर्यायपदमस्ति, अन्यत् रूपमस्ति. तव ते. मम मे, like that. तव ते. परिगतौ बीभत्सो शत्रुकर्षण. भ्रातरौ तव परिगतौ, तव भ्रातरौ परिगतौ. अनन्तरं तौ चैव आनय भद्रं ते पानीयं च त्वमानय. Bhadram I did not get. Tau means both. Bring them both. Tau chaiva anaya. Both your brothers, bring them, both of your brothers. Bring both the brothers. Bhadram means? Bhadram means Saukhyam. Means good luck. Okay? Good luck. Bhadram. Sukham bhavatu iti. Kushalam bhavatu. Sukham bhavatu. अथवा सुखेन आनयतु. Mangalam bhavatu. Bhadram. Bring both the brothers. Mangalamastu. Bring both the brothers and water also. एव मुक्तः गुडाकेशः प्रगृह्य शशरं ददत्. एवं उक्तो Gudakesh means Arjuna went along with the Dhanuhu. Evam ukto. After
After Yudhishthira saying Gudakash went with the Dhanuhu, Sasaram Dhanuhu. So Gudakesha, what is Gudakesha? Gudakesha is Arjuna. Why is called Gudakesha? No. He could conquer sleep. Huh? Without sleeping, he could. Atandrita iti. The Gudaka is like when you are sleepy, what happens is sleepiness. Like you are like, what is it called in? Is it drowsy, Mahoday? Drowsy. You lose your balance. What is that, drowsy? Gudakesha. The Gudaka, the sleepiness, he has tasya ishaha tat jitavan iti. Couldn't get it. Gudaka ishaha. Gudaka is sleepiness. So he has conquered the sleepiness. Arjuna had conquered the sleepiness. That's why he is called Gudakesha. Actually. And so what he did, Pragrihya Sasaram Dhanuhu. Conquered the Alasyam. Nidra Alasya. Nidra. Nidra. Conquered the Nidra. Gudaka Isha. Isha means Ishvara, no? Isha means Ishvara, no? Isha means Prabhu, or who has conquered, who commands. So, Pragrihya Sasaram Dhanuhu. So, tada eva muktaha, tada Yudhishthirena eva muktaha, evam adishtaha Gudakeshaha Arjunaha. Pragrihya Sasaram Dhanuhu. So, Dhanu Pragrihya. Dhanu ityukta. Gurya means hold. Api gruhnatu. Hold, no? Gurya means hold. Or God. Gruhnatu. Prathamam. Sasaram dhanu gruhnatu tada gacchatu. Gacchatu na. Gudakesha eva tad dhanu pragrihya, tad chapam pragrihya. Chapa, sharasahitam chapam pragrihya. Sharam api, ityukte banam api. अनन्तरं धनुः इत्युक्ते चापमपि प्रगृह्य गृहीत्वा सः ततः प्रस्थितः. So he started from there. Okay. लोट्लकार नास्ति. यमुक्तः इति उक्तः एवं. Other should bear me for my less knowledge of English. No, uttama asti. Uttama. So, this one is completing the sentence. Amukta khadgo medhavi tatsara pratyapadyata. So, this one is continued here. Evamukto gudakesha pragrihya sasaram dhanuhu. Dhanuhu grihitva. Dhanuhu iti napumsakalinga shabda asti. Dhanuhu. Dhanushi dhanushi. So, tatta chapam सशरं बाणसहितं चापं इत्युक्ते तत्र तस्य सरं गृहीत्वा गाण्डीवादिकं गृहीत्वा आमुक्तखड्ग इत्युक्ते किम्? He opened the sword. Khadga is it took a sword. Amukta. He released from the holder. He released from the holder. He took the whole sword. Khadga, amukta khadga. So khadgam haste gruhitva eva. So because now he is alert. There's something has happened to them. So dhanuhu
बाणं खड्गम् ओपन् स्वॉर्ड मेधावी सः बुद्धिमान् सः तत्सरः प्रत्यपद्यत तत्सरः सरः अपि नपुंसकलिङ्ग द्वितीया विभक्ति इत्युक्ते सरोवरं तत्सरोवरं जलाशयं प्रत्यपद्यत पुनः अन्वगच्छत् इति पुनः तत्सरोवरं जलाशयं प्रति अगच्छत् इति मेधावी इज अलर्ट बुद्धिमान् बुद्धिमान तत्सरः सो तत्सरः इत्युक्ते तत्सरः तं जलाशयं द्वितीया विभक्ति अस्ति सरः सरः सरस् सकारान्तपदमस्ति सरः सरसि सरांसि नपुंसकलिङ्गपदं सरः द्वितीया विभक्ति एकवचनमस्ति तत्सरः इत्युक्ते तत् जलाशयं प्रत्यपद्यत. So yeah, there are so many names for Arjuna also here. Vijaya, Kunti, Vijaya, Antram Bibhatsa, Shatrukarshana, Gudakesha, Medhavi. Param Tapa asti, Param Tapa. Actually, what is the real name? Dhananjaya. What is your real name? Nobody knows. Very difficult. Yatha Partha. Arjuna is a popular name. Yeah. Yudhishthira, Arjuna, Bhimasena, Nakula, Sahadeva, these are the original names, I think. But the Partha is generally applicable to Prithu's sons, Kunti Putra, and Madre also. Like Kunti, her name itself is also, we don't know exactly, because she was Kunti Bhojasya Putri iti Kunti. So then... Kunti Bhojasya Palita Putri, khalu? So, but Kunti iti... Dattaputri. Kunti tasya original name तथैव माद्री इति अस्ति. मद्रदेशस्य राजकुमारी अस्ति इति माद्री. Like original name we don't know. And then Gandhari अस्ति. Gandhara-deshasya putri iti Gandhari. We don't know her name. Kausalya अस्ति. So Kausala-deshasya राजकुमारी. Kunti. Kausalya. Prutha, correct. Prutha. तदर्थमेव अर्जुनस्य नाम पार्थ. अर्जुन युधिष्ठिर भीम सर्वे पार्था एव. सर्वे पार्था. That is not इति आगच्छति इति पार्थ. अधिकतया परन्तु अधिकतया इत्युक्ते भगवद्गीतायां महाभारते तु सर्वे पार्था. This Kunti means Shakuntala, Kuntala, good hair. Kausalya. कौसल्या कैकेयी केकयदेशस्य. महाभारते अपि कौसल्या अस्ति खलु? महाभारते कुत्र अस्ति? अहम् इदानीं न स्मरामि, परन्तु अस्ति. अग्रिमसप्ताहे अहं वदामि. प्रधान पात्र नास्ति, परन्तु कौसल्या अस्ति. भीष्मः तस्य पूर्वनाम अपि अन्यदेव. देवव्रत. सत्यवती. मत्स्यगन्धा. मत्स्यगन्धा इति तस्य नाम नासीत्. पराशर मुनि आशीर्वादं दत्तवान्. व्यासस्य जन्म अभवत्, तदनन्तरं सः आशीर्वादं दत्तवान् खलु? पूर्वे
पूर्वे मत्स्यस्य गन्धः तस्याः शरीरे देहे आसीत् तर्हि सः आशीर्वादं दत्तवान् इदानीं अतः इदानीं गन्धः मत्स्यस्य गन्धः न आगच्छति खलु But maybe the fishermen they didn't like it. I think they like Matsyagandha only, right? परन्तु येन कारणेनैव शान्तनु तत्र तस्याः आकर्षणम् अनुभूतवान् तस्याः सुगन्धेन एव सः तत्र आकर्षितवान् Okay, next one. Who wants to read? Mahoday, Kausalya in Mahabharata, was it grandmother of both sets of princes who fight the war? Who? Kausalya, the Udit Mahoday, what he said. Grandmother of whom? Grandmother of both sets of princes, the Pandavas and Kauravas. She was a grandmother. Grandmother how? From which side? Huh? It says in the multiple Kausalyas are there, and one of them was in Mahabharata. She was also I'm confused. One Janaka's wife in Mithila, who Janaka wanted to sell his kingdom and she convinced him not to. That is also one Kausalya. Maybe they are all belong to Kosala Desha. Oh. Yeah, that we know, right? Anybody want to read the next one? You want to try or Smriti begin? यतः पुरुषशार्दूलौ पानीयहरणे गतौ तौ ददर्श हतौ तत्र भ्रातरौ श्वेतवाहनः पुनः अन्यत् नाम श्वेतवाहनः नकुलसहदेवा द्वौ अपि पुरुषशार्दूल इति पानीयहरणौ गतौ तौ भ्रातरौ दृष्ट्वा हतौ भूमौ पतितवन्तौ तं दृष्ट्वा सः दर्शितवान् अर्जुनः तस्य द्वौ भ्रातरौ पुरुषशार्दूलौ इति सदृशं भ्रातरौ यः पानीयं हरणौ गतौ तं भूमौ तं दृष्ट्वा तं दृष्टवान् तत्र भ्रातरौ श्वेतवाहनः श्वेतवाहन अर्जुनः श्वेतवाहन अर्जुनः अर्जुनः तं दृष्टवान् प्रसुप्ताविव तौ दृष्ट्वा नरसिंहः सुदुःखितः
धनुरुद्यम्य कौन्तेयः व्यलोकयत तद्वनम् तौ सुप्ता दृष्ट्वा अर्जुनः नरसिंहः अर्जुनः दुःखितः अभवत् धनुर् उद्यम्य कौन्तेयः व्यलोकयत तद्वनं दृष्टवान् तद्वनं श्रान्तः भूत्वा तद्वनं प्रति गतवान् दृष्टवान् धनु उद्यम्य न पश्यन् धनुः उद्यम्य उपरि धनुः उद्यम्य इत्युक्ते चापं हस्ते गृहीत्वा सर्वत्र अपश्यत् वनम् अपश्यत् वनं प्रति इदानीम् अर्जुनः किं करोति अर्जुनः मेधावी अस्ति so attack somebody plan 1 second न पश्यत् तत्र किञ्चित् स भूतं तस्मिन् महावने सव्यसाची ततः श्रान्तः पानीयं सः अभ्यधावत् किं भवति सः तत्र किञ्चित् भूतम् अपि न पश्यति मनुष्यः न पश्यति तस्मिन् न पश्यति सव्यसाची इति अर्जुनः न तस्य नाम ततः श्रान्तः भूत्वा सः पानीयं प्रति अभ्यधावत् कुत्र अस्ति पानीयम् अत्र अस्ति सव्यसाची ततः श्रान्तपानीयं कमपि न दृष्टवान् इति सर्वत्र किञ्चित् आदयेन जलस्य समीपे न गतवान् सः सर्वत्र अपश्यत् कोऽपि अस्ति किं समीपे इति कमपि न दृष्टवान् इति ततः श्रान्तः पानीयं स्वाभ्यधावत् कोऽपि न पश्यत् दृष्टवान् अतः श्रान्तः भूत्वा पानीयं प्रति गतवान् अस्तु even after seeing this his brother dead, Arjuna also was a shant for drink, thirsty for water, and he also Davitwan towards the Paniyam. The minute they see water, they are more thirsty. So everybody was running towards water without seeing what is happened. Yeah, they are anyway. They are there. So first, let me get some strength. Then we'll see. Yeah. Nobody can imagine that they died because of this conversation. You're thirsty, you know. So, yeah. Difficult to control. He has conquered Gudaka, but he has not conquered Pipasa. Pipasa.